रूपश्च सहस्राजितनन्तजित् इष्टाविशिष्टः शिष्टेष्टाः शिखण्डी नहुषः वृषाः क्रोधः क्रोधकृतकर्ता विश्वो बाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपानिधीरधिष्ठानः मप्रमर्तः प्रतिष्ठितः स्कन्दः स्कन्दोधरो धरजो वरोदो वायुवाहनः वासुदेवं बृहतभानु रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरीजनेश्वरः अनुकूलः सतावरतः पदमी पदमः निवेक्षणः पदमो नाभोरविन्दाख्यः पदमः गर्भः शरीरभृत् महरधिरुर्धबुरुधात्मा महक्षो गरुडध्वजः अतुलः सरवो भीमः समयज्ञो हविहरिः सर्वलक्षाणलक्षाणो लक्ष्मीवान् समितं जयः विख्यारो रोहितो मार्गो हेतु दामो दरोः सहः महीधारो महाभागो वेगवान् मितासनः उद्भावः श्रवणदेवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः सस्तानः स्थानदो ध्रुवः परर्धि परमस्पष्ट तुष्टः पुष्टः सुवेक्षणः अजो महायशो भाव्यः जीतमिक्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्याधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीः पतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुविहो गभीरगहनो गुप्तश्चक्रः गदाधरः वेदः सङ्गोजितः कृष्ण द्रूढः सङ्कर्षणच्युतः वरुणं वारुणं वृक्षः पुष्पराक्षो महामनः।